यत्र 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 अमित्रान् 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 दिधक्षौ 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 प्रविशति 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 बलिनः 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 धाम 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 निस्सीमधाम्नि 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 ग्रस्तापः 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 ताप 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 शीर्णैः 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 प्रगुणितसिकतः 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 मौक्तिकैः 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 सौक्तिकेयैः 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 राशिः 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 वाराम् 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 अपाराम् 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 प्रकटयति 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 पुनः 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 वैरि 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 दारा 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 अश्रुपूरैः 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 वृद्धिं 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 निर्याति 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 निर्यापयतु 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 सः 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 दुरितानि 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 अस्त्रराजपधिः अस्त्रराजप्रदिः अस्त्रराजप्रदिः वः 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 यत्रामित्रान् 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 दिधक्षौ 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 प्रविशति बलिनो प्रविशति बलिनो प्रविशति बलिनो धामनिस्सीमधाम्नि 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 ग्रस्तापस्तापशीर्णैः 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 प्रगुणितसिकतो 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 मौक्तिकैश्चौक्तिकेयैः मौक्तिकैशौक्तिकेयैः मौक्तिकैशौक्तिकेयैः राशिर्वारामपाराम् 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 प्रकटयति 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 पुनर्वैरिदाराश्रुपूरैः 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 वृद्धिं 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 निर्याति निर्यापयतु निर्याति निर्यापयतु निर्याति निर्यापयतु सदुरितान्यस्त्रराज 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 प्रधिर्वः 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 यत्रामित्रान् दिधक्षौ प्रविशति बलिनो धामनिस्सीमधाम्नि यत्रामित्रान् दिधक्षौ प्रविशति बलिनो धामनिस्सीमधाम्नि यत्रामित्रान् दिधक्षौ प्रविशति बलिनो धामनिस्सीमधाम्नि
ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैः शौक्तिकेयैः ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैशौक्तिकेयैः ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैशौक्तिकेयैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु सदुरितान्यस्त्रराजप्रधिर्वः वृद्धिं निर्याति निर्यापयतु सदुरितान्यस्त्रराजप्रधिर्वः वृद्धिं निर्याति निर्यापयतु सदुरितान्यस्त्रराजप्रधिर्वः यत्रामित्रान्दिधक्षौ प्रविशति बलिनो धामनि सीमधाम्नि ग्रस्तापस्तापशीर्णैः प्रगुणितसिकतो मौक्तिकैः शौक्तिकेयैः राशिर्वारामपारां प्रकटयति पुनर्वैरिदाराश्रुपूरैः वृद्धिं निर्याति निर्यापयतु सदुरितान्यस्त्रराजप्रधिर्वः